पार्थ पितृण्णत पितामहन् आचार्यन् मोतुलान् भ्रातॄन् पुत्रान् पौत्रान् सखिं तथा तत्क्षेत्रं यच्च यादृक् च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु न च मस्तानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थो ममात्मा भूतभावना न च मां तानि कर्माणि निबध्नन्ति धनुञ्जयः उदासीनो वदासीनं नासक्तं तेषु कर्मसु सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धया ते प्राप्नुवन्ति मामेव सर्वभूतैः ते रता तत्रैकस्थं जगत्कृष्णं प्रभैभक्तं ननेकदा अपश्यन् देवदेवस्य शरीरे पाण्डवस्तदा दंष्ट्राकराळानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास संन्यासं कर्मणां कृष्ण पुनर्योगं च शांससि।